हरि ओम्। नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 9मं दिनम्। अस्तु, स्वागतं। वयं गतकक्षायाः पुनस्मरणं कृत्वा वयम् अग्रे सरामः। तत्र उपदेशे अजनुनासिक इत् तथा आदिरन्तेन सहेत अनयोः सूत्रयोः अध्ययनं वयं कृतवन्तः। तत्र प्रत्याहार निर्माणं कथं भवति इत्यपि ज्ञातवन्तः। तत्र उपदेशे अजनुनासिक इति इत्यत्र पदचतुष्टयं वर्तते। तत्र उपदेशे विद्यमानः यः अच्वर्णः स तु अनुनासिकः अच्वर्णः, तस्य इत् संज्ञा भवति इति सूत्रार्थः। उदाहरणं लन् इति सूत्रे लकारोत्तर अकारः अनुनासिकः वर्तते, अतः अनेन सूत्रेण तस्य अकारस्य इत् संज्ञा भवति इति ज्ञातवन्तः। तथैव अग्रे आदिरन्तेन सहेत इत्यनेन सूत्रेण पुनः तत्र आदिवर्णः अन्त्येन इता सहितः आदिवर्णः स्वस्य संज्ञा भवति इति ज्ञातं। तत्र पुनः आदिवर्णः प्लस् अन्त्यवर्णः अन्त्य इत् वर्णः इति चेत् उदाहरणम् अण् इति प्रत्याहार निर्माणं तत्र भवति। उदाहरणम् अकारः आदिवर्णः, नकारः इत् वर्णः, तस्य समुदायस्य अन्त्य इत् वर्णः तत्र भवति, अतः अण् इति प्रत्याहार निर्माणं तत्र भवति। पुनः अक्, अङ्, अच्, अट् एवं प्रत्याहार निर्माणं भवति इति ज्ञातं। तत्र 44 प्रत्याहाराः अत्र अनेन सूत्रेण निर्मातुं शक्यन्ते। तथैव मागेश्वरसूत्रेभ्यः भिन्नाः अपि प्रत्याहाराः भवन्ति। तत्र पुनः अष्टौ प्रत्याहाराः सन्ति इत्यपि ज्ञातम्। अस्तु, इदानीं अत्र संज्ञाप्रकरणे आहत्य 14 सूत्राणि इति ज्ञातं। पुनः तत्र उपदेशे अजनुनासिक इत् इति सूत्रं तु तत्र द्वितीयप्रकरणे अच् प्रकरणे विद्यमानं सूत्रम् अत्र संज्ञाप्रकरणे अस्माभिः पठितं। यतः तत्र लन् सूत्रे मध्ये विद्यमानस्य अकारस्य इत्संज्ञा भवति इति ज्ञातुम् अस्य सूत्रस्य आवश्यकता अस्ति इति कारणेन अत्र संज्ञाप्रकरणे इदं सूत्रम् अस्माभिः पठितम्। आहत्य 15 सूत्राणि अत्र अस्मिन् प्रकरणे सन्ति इति ज्ञातव्यम्। तत्र पुनः 5 सूत्राणाम् अध्ययनम् इदानीम् एतावत्पर्यन्तं कृतम्। एकवारं मूलपाठस्य अध्ययनम् एकवारं करिष्यामः। अस्तु, इदानीम् अत्र पश्यामः चेत् तत्र साक्षात् लघुसिद्धान्तकौमुद्यां मूलं यद् अस्ति तत् अत्र आनीय अत्र अहं स्थापितवान् एकत्र। प्रतिपदं वयम् एकवारं पठामः, अर्थं च अवगच्छामः। अस्तु, प्रथमं तत्र 14 माहेश्वरसूत्राणि तद् दत्तानि सन्ति, आयुन् इत्यतः आरभ्य हल् पर्यन्तं। पुनः तत्र इति माहेश्वराणि इति उक्तं। तत्र इति माहेश्वराणि सूत्राणि, अत्र महेश्वरात् आगतानि इति माहेश्वराणि, अतः माहेश्वराणि सूत्राणि इमानि इति तत्र व्याख्या वर्तते। पुनः सूत्राणि अनादिसंज्ञार्थानि, अत्र सूत्राणि अनादिसंज्ञार्थानि, अत्र अनादिसंज्ञार्थानि इति एकं पदं, सूत्राणि इति पृथक् पदम्। अत्र इमानि सूत्राणि, एतानि सूत्राणि किमर्थं सन्ति इति चेत् अनादिसंज्ञार्थानि, अण् इत्यादि संज्ञायाः निर्माणार्थं, संज्ञानां निर्माणार्थम् इमानि सूत्राणि सन्ति इति अत्र उच्यते। अत्र अण् इति कथं संज्ञा भवति इति चेत् आदिरन्तेन सहेत इत्यनेन अकारादारभ्य नकार इत् वर्णपर्यन्तं विद्यमानानां वर्णसमुदायस्य व्यवहारं कर्तुम् अण् इति संज्ञा भवति। अत्र वर्णसमुदायस्य न, वर्णसमुदाये विद्यमानानाम् अवयवानां व्यवहारं कर्तुम् अत्र अण् संज्ञा भवति। तद्वतेव अन्ये प्रत्याहाराः अपि निर्मीयन्ते इति ज्ञातम्। अतः अण् आदि अण्
इत्यादि प्रत्याहार निर्माणार्थम् इमानि सूत्राणि सन्ति इति उच्यते. अत्र अनादि इत्यनेन चतुर्चत्वारिंशत् प्रत्याहाराः तत्र गृह्यन्ते. अत्र एकं स्मर्तव्यं, यत्र यत्र प्रत्याहारनिर्देशः भवति तत्र केवलं शास्त्रे प्रयुक्तानामेव तत्र व्यवहारः अस्ति इति ज्ञातव्यम्. अत्र यद्यपि 300 प्रत्याहाराः तत्र भवितुम् अर्हन्ति, तथापि शास्त्रे ये प्रत्याहाराः निर्मातुं प्रयुक्ताः सन्ति तेषामेव प्रत्याहारः इति व्यवहारः. अतः अत्र अनादि इति शब्देन अनादि प्रत्याहाराः चतुर्चत्वारिंशत् एव तत्र, परन्तु अन्ये प्रत्याहाराः अत्र न उच्यन्ते. अतः सूत्राणि इमानि अनादिसंज्ञार्थानि, अनादि अण् इत्यादि संज्ञानिर्माणार्थम् इमानि सूत्राणि भवन्ति इति अस्य वाक्यस्य अर्थः. तथैव येषाम् अन्त्याः इतः, येषाम् इत्युक्ते एतेषां केषां सूत्राणाम् अन्त्याः, सूत्राणाम् अन्त्याः, अन्त्याः न अन्ते भवाः. अत्र ये वर्णाः येषु सूत्रेषु अन्ते भवन्ति ते वर्णाः इतः इति उच्यन्ते. अत्र येषां सूत्राणाम् अन्त्याः वर्णाः इत् संज्ञकाः इति उच्यते. पुनः अत्र इतः इति इत् इत्यस्य प्रथमा बहुवचनरूपम्. अतः येषाम् अन्त्याः इतः. पुनः अकारादिषु अकारः उच्चारणार्थः, अकारादिषु अकारः उच्चारणार्थः. अत्र अकारादिषु, अत्र अकारादारभ्य यः अकारः मध्ये मध्ये श्रूयते सः अकारः उच्चारणार्थः. उदाहरणं हयवर, हयवर इत्यत्र ह इत्यत्र वर्णद्वयं तत्र अस्ति, हकारः अस्ति तथा अकारः अपि अस्ति. उदाहरणं यकारं स्वीकुर्मः, तत्र यकारः अस्ति अकारः अस्ति. पुनः वकार वा इति वदामः चेत् तत्र वकारः अकारः. पुनः रेफ रा इति वदामः चेत् पुनः तत्र रेपः अकारः. एवं तत्र सर्वत्रापि वर्णद्वयं वर्तते. हयवरल ञमगणन झभगढद, एवं तत्र सर्वत्रापि अकारः वर्तते. परन्तु अत्र इत् वर्णान् विहाय अन्यत्र सर्वत्रापि अकारः वर्तते. सः अकारः उच्चारणार्थः इति उच्यते. अकारादिषु अकारादिषु अकारः उच्चारणार्थः, उच्चारणार्थं ते अकाराः सन्ति इति उच्यते. पुनः लण् मध्ये तु इत् संज्ञकः. लण् मध्ये एकं पदम् इत् संज्ञकः, क्षम्यतां, लण् मध्ये तु इत् संज्ञकः. लण् मध्ये, लण् सूत्रे, लण् इति सूत्रे तत्र मध्ये यः अकारः अस्ति सः अकारः इत् संज्ञकः इति उच्यते. तत् कथं तत्र इत् संज्ञा भवति इति वयं जानीमः. इदानीं सम्पूर्णम् एकवारं पठामः. इति माहेश्वरसूत्राणि, सूत्राणि अनादिसंज्ञार्थानि, येषामन्त्याः इतः, हकारादिषु अकारः उच्चारणार्थः, लण् मध्ये तु इत् संज्ञकः. अस्तु, इदानीं तत्र प्रथमं सूत्रं भवति हलन्त्यम् इति. अत्र उपदेशे अन्त्यं हलित् स्यात्, उपदेशे अन्त्यं हल् इत् स्यात्. उपदेशे, उपदेशो नाम आद्योच्चारणम्. अत्र उच्यते उपदेश आद्योच्चारणमिति. उपदेशे यः हल् वर्णः अन्ते भवति, नो चेत् यः वर्णः अन्ते अस्ति सः वर्णः अल् भवति, तादृशः वर्णः हित् भवति. इत्युक्ते इत् तस्य इत् इति संज्ञा भवति इति अत्र उच्यते. अतः उपदेशे अन्त्यं हल् इत् स्यात् इति अत्र अर्थः. अत्र सरलः एव भवति इति मन्ये. तथैव अग्रे उपदेश आद्योच्चारणम्, उपदेशः आद्योच्चारणम्. अत्र को नाम उपदेशः? अत्र उपदेशः इत्युक्ते आद्योच्चारणम्.
पुनः आद्योच्चारणस्य कथं विग्रहः भवति इति अस्माभिः पूर्वमेव ज्ञातम्. अतः उपदेशो नाम आद्योच्चारणम्. अत्र सूत्रेषु अदृष्टं पदं सूत्रान्तराद् अनुवर्तनीयं सर्वत्र. अत्र एतत्तु सामान्यनियमरूपेण अत्र उक्तं वर्तते. यद्यत् पदं सूत्रे न दृष्टं भवति इत्युक्ते यद्यत् पदं सूत्रे साक्षात् न उक्तं भवति, यदि तत्पदम् आवश्यकं भवति, पूर्वतनात् सूत्रात् अत्र तत्पदम् अस्मिन् सूत्रे अनुवर्तनीयम्, एतादृशमेव सर्वत्र करणीयम् इति अत्र जस्ट गिव्स ए क्लू दैट दिस बिहेवियर विल हैपन वेयरएवर इट इज नीडेड. सो सर्वत्र एतादृशमेव करणीयम्. सो सूत्रेषु अदृष्टं पदं, परन्तु तत् पदम् आवश्यकं भवति अर्थावगमने. तादृशं पदं सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अन्यसूत्रात् अत्र अनुवर्तनीयम्, एतादृशमेव सर्वत्र करणीयम्. यत्र यत्र सूत्रेषु अदृष्टं पदं भवति तत्सर्वं पूर्वसूत्रात् अनुवर्तनीयम् इति अर्थः. See, just introduces to the concept of anuvritti in this statement. Agre adarsanam lopah. Prasaktasya adarsanam lopasanyam syat. Prasaktasya adarsanam lopasanyam syat. So adarsanam lopasanyam syat. Yad na drishyate tad lopasanyam tasya lopasanya bhavati. Samyak. अत्र न पुनः अत्र अस्माभिः विस्तारेण अर्थः दृष्टः. अत्र अदर्शनम् इत्युक्ते उच्चारणशून्यत्वं नो चेत् अनुच्चारणत्वमेव अदर्शनम् इति ज्ञातं. पुनः कीदृशम् अदर्शनम् इत्युक्ते प्रसक्तस्य अनुच्चारणत्वं यत् पूर्वम् आसीत् तस्य अदर्शनं यदा भवति तादृश अदर्शनमेव लोप इति संज्ञया ज्ञायते इति ज्ञातम्. अत्र प्रसक्तस्यादर्शनं लोपसंज्ञं स्यात्. And the next सूत्रं तस्य लोपः. So तस्य इतो लोपः स्यात्. तस्य इतः लोपः स्यात्. अत्र पुनः इतः इति पदम् उपदेशे अजनुनासिक इत् इत्यस्मात् इत् इति पदम् अत्र अनुवर्तते. तत्तु षष्ट्या परिणम्यते. अतः तस्य इतः लोपः स्यात्. तस्य लोपः स्यात् साक्षात् सूत्रादेव अत्र सूत्रान्वयः एव भवति. मध्ये इतः इति अनुवृत्तं पदं तत्र भवति. अतः तस्य इतः लोपः स्यात्. पुनः नादयो नाध्यर्थाः. अत्र नादयः अनाद्यर्थाः. नादयः नाम अत्र सूत्रेषु नकारः ककारः ङकारः चकारः एते नादयः इति उच्यन्ते. अत्र letters which are starting with nakara, like nakara, like nadayah, nakara, kakara, ngakara, chakara, takara, nakara, makara, and so on. So they are all nadayas. They are all nadi and nadayah in bahuvachanam. So nadayah अनाद्यर्थाः. किमर्थं एते वर्णाः सन्ति नकारः ककारः ङकारः चकारः एते वर्णाः अनाद्यर्थं सन्ति. अण् इत्याद्यर्थं ते वर्णाः सन्ति. अण् इत्युक्ते पुनः प्रत्याहारम् इत्युक्ते प्रत्याहारनिर्माणार्थं ते नादयः सन्ति इति अर्थः. अतः नादयो अनाद्यर्थाः. अत्र एकम् अस्माभिः स्मर्तव्यं. किमर्थम् एतद् वाक्यम् अत्र दत्तम् इति चेत् अस्माभिः पूर्वमेव दृष्टं तत्र यदि काचित् संज्ञा भवति, संज्ञया किञ्चित् प्रयोजनं भवति चेदेव सा संज्ञा भवितुम् अर्हति. तत्र संज्ञां कृत्वा यदि तस्याः प्रयोगः कुत्रापि न दृश्यते तर्हि सा संज्ञा व्यर्था भवति. इति कारणात् यदि प्रयोजनवती एव संज्ञा इति अस्माभिः ज्ञातं
तत्र उदाहरणं तवतु इत्यत्र ककारस्य किञ्चित् प्रयोजनमस्ति, अतः एव ककारस्य इत् संज्ञा भवति। पुनः तवतु इत्यत्र उकारः अपि उकारस्य अपि इत् संज्ञा भवति, यतः उकारस्य अपि किञ्चन प्रयोजनं भवति। यथा यत्र यत्र प्रयोजनं भवति तत्र एव इत् संज्ञा, न केवलम् इत् संज्ञा, संज्ञा तु तत्रैव भवति इति ज्ञातम् अस्माभिः। तद्वदेव अत्र हलन्त्यम् इत्यनेन नादीनाम् इत् संज्ञा कृता। इदानीं तया इत् संज्ञया किं प्रयोजनम् इति पृच्छामश्चेत् तस्य उत्तरं नादयो अनाद्यर्थाः। इत्युक्ते किमर्थम् एते इत् संज्ञकाः सन्ति इति चेत् अनादि इति प्रत्याहार निर्माणार्थम् एते वर्णाः सन्ति इति अत्र उच्यते। अतः प्रत्याहार निर्माणमेव तत्र प्रयोजनम्, अतः एव एतेषाम् इत् संज्ञा इत् इति संज्ञा भवति इति अर्थः। तथैव अग्रिमं सूत्रम् आदिरन्त्येन सहेता। अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। So it's very straightforward. अन्त्येन इता सहितः आदिः, आदिवर्णः यदा अन्त्यवर्णेन सहितः भवति, सः अन्त्यवर्णः कीदृशः इत्युक्ते इत् वर्णः। सो इत् वर्णेन तादृशेन अन्त्येन सहितः आदिवर्णः मध्यगानां तथा स्वस्य च संज्ञा भवति इति चेत् आयि ऊम् इत्यत्र अण् इति प्रत्याहार निर्माणे आदिवर्णः अकारः, अन्त्यवर्णः नकारः, एतादृशं निर्मितं नाम नो चेत् संज्ञा, यथा अण् इति संज्ञा भवति प्रत्याहारः, सः प्रत्याहारः स्वस्य च मध्यगानां च संज्ञा भवति। अतः अण् इति उच्यमाने स्वस्य इत्युक्ते आदिवर्णस्य, अत्र आदिवर्णः अण् इत्यत्र आदिवर्णः अकारः, अकारस्य तथा मध्यगानां मध्ये विद्यमानानाम्, अत्र कयोः मध्ये विद्यमानानाम् आदि अन्तवर्णयोः मध्ये विद्यमानानाम्। अत्र आयुन् इत्यत्र अकारः आदिवर्णः, नकारः अन्त्यवर्णः, मध्ये विद्यमानौ द्वौ वर्णौ अत्र भवतः इ अण्ड् उ। सो अनयोः च संज्ञा भवति आदिवर्णस्य तथा स्वस्य च मध्यगानां च संज्ञा भवति। आदिवर्णः स्वस्य वर्णः इत्युक्ते आदिवर्णः, तत्र अकारः प्लस् मध्यगानाम् इकारः उकारः, अतः अकारस्य इकारस्य उकारस्य त्रयाणामपि पृथक् पृथक् अण् इति संज्ञा भवति इति अत्र अर्थः। अत्र उदाहरणं दर्शितं, यथा अणिति आयि उ वर्णानां संज्ञा। यथा उदाहरणम् अण् इत्यत्र अण् इति चेत् तत्र आ इ उ एतेषां वर्णानां संज्ञा भवति अण् इति। अत्र वाक्यं सरलमस्ति इति मन्ये। एवम् अच् हल् अल् इत्यादयः एतादृशमेव, यथा हन् इत्यत्र आ इ उ वर्णानां संज्ञा भवति, तद्वदेव अच् हल् अल् इत्यादीनाम् इत्युक्ते 44 प्रत्याहाराणामपि अर्थः नो चेत् संज्ञा एतादृशी एव भवति इति ज्ञातव्यम्। So I think that's what we studied in last 3 classes. So whatever we studied in last 3 classes, this is what we studied from the Moola text. Of course, we have that Mangala shloka also, Natva Saraswati Devi. So this shloka plus the text what we studied just now, that's the content of last 3 sessions. अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।